कर्मजं बुद्धियुक्ता हि। कर्मजं बुद्धियुक्ता हि। फलं त्यक्त्वा मनीषिणः। फलं त्यक्त्वा मनीषिणः। फलं त्यक्त्वा मनीषिणः। फलं त्यक्त्वा मनीषिणः। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। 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 जन्मबन्धविनिर्मुक्ताः। जन्मबन्धविनिर्मुक्ता। जन्मबन्धविनिर्मुक्ताः। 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 पदं गच्छन्त्यनामयम्। पदं गच्छन्त्यनामयम्। पदं गच्छन्त्यनामयम्। पदं गच्छन्त्यनामयम्। पदं गच्छन्त्यनामयम्। पदं गच्छन्त्यनामयम्। जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम्। जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम्। जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलं। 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 बुद्धिर्व्यतितरिष्यति। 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 यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति। तदा गन्तासि निर्वेदम्। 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 श्रोतव्यस्य श्रुतस्य च। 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 तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति। तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। श्रुतिभिः प्रतिपन्ना ते। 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 यदा स्थास्यति निश्चला। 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 यदा स्थास्यति। स्थास्यति निश्चला। श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला। श्रुतिभिः प्रतिपन्ना ते यदा स्थास्यति निश्चला। श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला। श्रुतिभिः प्रतिपन्ना ते यदा स्थास्यति निश्चला। समाधावचला बुद्धिस्। समाधावचला बुद्धिस्। समाधावचला बुद्धिस्। समाधावचला बुद्धिस्। समाधावचला बुद्धिस्। समाधावचला बुद्धिस्। तदा योगमवाप्स्यसि। तदा योगमवाप्स्यसि। तदा योगमवाप्स्यसि। तदा योगमवाप्स्यसि। तदा योगमवाप्स्यसि। तदा योगमवाप्स्यसि। समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला। श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला। समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच। अर्जुन उवाच। स्थितप्रज्ञस्य का भाषा। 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 समाधिस्थस्य केशव। समाधिस्थस्य केशव। समाधिस्थस्य केशव। समाधिस्थस्य केशव। समाधिस्थस्य केशव। समाधिस्थस्य केशव। स्थितप्रज्ञस्य का भाषा। समाधिस्थस्य केशव। स्थितप्रज्ञस्य का भाषा। समाधिस्थस्य केशव। स्थितधीः किं प्रभासेत। स्थितधीः किं प्रभासेत। स्थितधीः किं प्रभाषेत। स्थितधीः किं प्रभाषेत। स्थितधीः किं प्रभाषेत। स्थितधीः किं प्रभाषेत। किमासीत व्रजेत किम्। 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 स्थितधीः किं प्रभाषेत। किमासीत व्रजेत किम्। स्थितधीः किं प्रभाषेत। किमासीत व्रजेत किम्। स्थितप्रज्ञस्य का भाषा। समाधिस्थस्य केशव। स्थितप्रज्ञस्य का भाषा। समाधिस्थस्य केशव। स्थितधीः किं प्रभाषेत। किमासीत व्रजेत किम्। स्थितधीः किं प्रभाषेत। किमासीत व्रजेत किम्। श्रीभगवानुवाच। श्रीभगवानुवाच। प्रजहाति यदा कामान्। प्रजहाति यदा कामान्। प्रजहाति यदा कामान्। प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। सर्वान् पार्थमनोगतान्। सर्वान् पार्थमनोगतान्। सर्वान् पार्थमनोगतान्। प्रजहाति यदा कामान् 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 सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः। आत्मन्येवात्मना तुष्टः। आत्मन्येवात्मना तुष्टः। आत्मन्येवात्मनः तुष्टः। आत्मन्येवात्मना तुष्टः। आत्मन्येवात्मना तुष्टः। स्थितप्रज्ञस्तदुच्यते। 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 आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते। आत्मन्ये है आत्मन्येवात्मना तुष्टः। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते है। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते। प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान्। प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते। दुःखेष्वनुद्विग्नमनाः। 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 सुखेषु विगतस्पृहः। सुखेषु विगतस्पृहः। सुखेषु विगतस्पृहः। सुखेषु विगतस्पृहः। सुखेषु विगतस्पृहः। सुखेषु विगतस्पृहः। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। वीतरागभयक्रोधः। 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 स्थितधीर्मुनिरुच्यते। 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 दुःखे अच वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहः। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहस्। यः सर्वत्रानभिस्नेहस्। यः सर्वत्रानभिस्नेहस्। यः सर्वत्रानभिस्नेहस्। यः सर्वत्रानभिस्नेहस्। यः सर्वत्रानभिस्नेहस्। तत्तत्प्राप्य शुभाशुभम्। तत्तत्प्राप्य शुभाशुभम्। तत्तत्प्राप्य शुभाशुभम्। तत्तत्प्राप्य शुभाशुभम्। तत्तत्प्राप्य शुभाशुभम्। तत्तत्प्राप्य शुभाशुभम्। यः सर्वत्रानभिस्नेहस् तत्तत्प्राप्य शुभाशुभम्। यः सर्वत्रानभिस्नेहस् तत्तत्प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टि। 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 तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठितः। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। नाभिनन्दति न द्वेष्टि। तस्य प्रज्ञा प्रतिष्ठिता। नाभिनन्दति न द्वेष्टि। तस्य प्रज्ञा प्रतिष्ठिता। यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम्। यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टि। तस्य प्रज्ञा प्रतिष्ठिता। नाभिनन्दति न द्वेष्टि। तस्य प्रज्ञा प्रतिष्ठिता। सुंदर। यदा संहरते चायं। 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 कूर्मोऽङ्गानीव सर्वशः। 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 यदा संहरते चायं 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 कूर्मोऽङ्गानीव सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यस् तेभ्यस्। इन्द्रियाणीन्द्रियार्थेभ्यस्। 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 तस्य प्रज्ञा प्रतिष्ठिता। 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 इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते। विषया विनिवर्तन्ते। विषया विनिवर्तन्ते। विषया विनिवर्तन्ते। विषया विनिवर्तन्ते। विषया विनिवर्तन्ते। निराहारस्य देहिनः। निराहारस्य देहिनः। निराहारस्य देहिनः। निराहारस्य देहिनः। निराहारस्य देहिनः। निराहारस्य देहिनः। विषया विनिवर्तन्ते निराहारस्य देहिनः। विषया विनिवर्तन्ते निराहारस्य देहिनः। रसवर्जं रसोऽप्यस्य। रसवज्रं रसोऽप्यस्य। रसवर्जं रसोऽप्यस्य। रसवज्रं रसोऽप्यस्य। वर्जं है वर्जं रसवर्जं रसोऽप्यस्य। रसवज्रं रसोऽप्यस्य। वज्रं होइन वर्जं वर्जं वर्जं। रसवर्जं रसोऽप्यस्य। रसवज्रं रसोऽप्यस्य। परं दृष्ट्वा निवर्तते। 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 रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। रसवज्रं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। रसवज्रं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। विषया विनिवर्तन्ते निराहारस्य देहिनः। विषया विनिवर्तन्ते निराहारस्य देहिनः। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। रसवज्रं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय। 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 पुरुषस्य विपश्चितः। पुरुषस्य विपश्चितः। पुरुषस्य विपश्चितः। पुरुषस्य विपश्चितः। पुरुषस्य विपश्चितः। पुरुषस्य विपश्चितः। यततो ह्यपि कौन्तेय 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 पुरुषस्य विपश्चितः। इन्द्रियाणि प्रमाथीनि हरन्ति इन्द्रियाणि प्रमाथीनि। इन्द्रियाणि प्रमाथीनि। इन्द्रियाणि प्रमाथीनि। इन्द्रियाणि प्रमाथीनि। इन्द्रियाणि प्रमाथीनि। इन्द्रियाणि प्रमाथीनि। हरन्ति प्रसभं मनः। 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 इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। प्रमाथीनि हरन्ति प्रसभं मनः। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः। इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य। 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 युक्त आसीत मत्परः। युक्त आसीत मत्परः। युक्त आसीत मत्परः। युक्त आसीत मत्परः। वशे हि यस्येन्द्रियाणि। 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 तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। तानि सर्वाणि संयम्य युक्त आसीत मत्परः। तानि सर्वाणि संयम्य युक्त आसीत मत्परः। वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ॐ।